ओं श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो हरिः ओम। अथ श्री अंगारक अष्टोत्तर शतनामावलिः। ॐ महेशुताय नमः। ॐ महाभागाय नमः। ॐ मंगलाय नमः। ॐ मंगलप्रदाय नमः। ॐ महावीराय नमः। ॐ महाशूराय नमः। ॐ महाबलपराक्रमाय नमः। ॐ महारौद्राय नमः। ॐ महाभद्राय नमः। ॐ माननीयाय नमः। ॐ दयाकराय नमः। ॐ मानदाय नमः। ॐ अमर्षणाय नमः। ॐ क्रूराय नमः। ॐ तापपापविवर्जिताय नमः। ॐ सुप्रतीपाय नमः। ॐ सुताम्राक्षाय नमः। ॐ सुब्रह्मण्याय नमः। ॐ सुख नमः। ॐ वक्रस्तम्भादिगमनाय नमः। ॐ वरेण्याय नमः। ॐ वरदाय नमः। ॐ सुखिने नमः। ॐ वीरभद्राय नमः। ॐ विरूपाक्षाय नमः। ॐ विदूरस्थाय नमः। ॐ विभावसवे नमः। ॐ नक्षत्रचक्रसञ्चारिणे नमः। ॐ क्षत्रपाय नमः। ॐ क्षात्रवर्जिताय नमः। ॐ क्षयवृद्धिविनिर्मुक्ताय नमः। ॐ क्षमायुक्ताय नमः। ॐ विचक्षणाय नमः। ॐ अक्षीणफलदाय नमः। ॐ चक्षुर्गोचराय नमः। ॐ शुभलक्षणाय नमः। ॐ वीतरागाय नमः। ॐ वीतभयाय नमः। ॐ विज्वराय नमः। ॐ विश्वकारणाय नमः। ॐ नक्षत्रराशिसञ्चाराय नमः। ॐ नानाभयनिकृन्तनाय नमः। ॐ कमनीयाय नमः। ॐ दयासाराय नमः। ॐ कनत्कनकभूषणाय नमः। ॐ भयघ्नाय नमः। ॐ भव्यफलदाय नमः। ॐ भक्ताभयवर नमः। ॐ शत्रुहन्त्रे नमः। ॐ समोपेताय नमः। ॐ शरणागतपोषकाय नमः। ॐ साहसाय नमः। ॐ सद्गुणाय नमः। ॐ अध्यक्षाय नमः। ॐ साधवे नमः। ॐ समरदुर्जयाय नमः। ॐ दुष्टदूराय नमः। ॐ शिष्टपूज्याय नमः। ॐ सर्वकष्टनिवारकाय नमः। ॐ दुश्चेष्टवारकाय नमः। ॐ दुःखभञ्जनाय नमः। ॐ दुर्धराय नमः। ॐ हरये नमः। ॐ दुःस्वप्नहन्त्रे नमः। ॐ दुर्धर्षाय नमः। ॐ दुष्टगर्वविमोचकाय नमः। ॐ भरद्वाजकुलोद्भूताय नमः। ॐ भूसुताय नमः। ॐ भव्यभूषणाय नमः। ॐ रक्ताम्बराय नमः। ॐ रक्तवपुषे नमः। ॐ भक्तपालनतत्पराय नमः। ॐ चतुर्भुजाय नमः। ॐ गदाधारिणे नमः। ॐ मेषवाहनाय नमः। ॐ अमिताशनाय नमः। ॐ शक्तिशूलधराय नमः। ॐ शक्ताय नमः। ॐ शस्त्रविद्याविशारदाय नमः। ॐ तार्किकाय नमः। ॐ तामसाधाराय नमः। ॐ तपस्विने नमः। ॐ ताम्रलोचनाय नमः। ॐ तप्तकाञ्चनशङ्काशाय नमः। ॐ रक्तकिञ्जल्कसन्निभाय नमः। ॐ गोत्राधिदेवाय नमः। ॐ गोमध्यचराय नमः। ॐ गुणविभूषणाय नमः। ॐ अश्रुजे नमः। ॐ अङ्गारकाय नमः। ॐ अवन्तीदेशाधीशाय नमः। ॐ जनार्दनाय नमः। ॐ सूर्ययाम्यप्रदेशस्थाय नमः। ॐ यौवनाय नमः। ॐ याम्यदिक्मुखाय नमः। ॐ त्रिकोणमण्डलगताय नमः। ॐ त्रिदशाधिपसन्नुताय नमः। ॐ शुचये नमः। ॐ शुचिकराय नमः। ॐ शूराय नमः। ॐ शुचिवस्याय नमः। ॐ शुभावहाय नमः। ॐ मेषवृश्चिकराशीषाय नमः। ॐ मेधाविने नमः। ॐ मितभाषणाय नमः। ॐ सुखप्रदाय नमः। ॐ सुरूपाक्षाय नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। इति श्री अङ्गारक अष्टोत्तर शतनामावलिः सम्पूर्णम्। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ॐ नमः शिवाय।